प्रिय प्रेक्षकाः नमस्ते। सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। आभ्यन्तर विमानयात्राशुल्के केन्द्रसर्वकारेण कृतानि नियन्त्रणानि स्थगयन्ति। मार्च मासस्य 33 दिनात् प्रभृति यात्राशुल्कनियन्त्रणं स्थगयेत्। अस्य नियन्त्रणस्य पश्चात् च आभ्यन्तर विमानयात्रा शुल्कं वर्धापयितुं विमानयात्रासङ्घाः प्राप्ताः भवन्ति। अनियन्त्रणपश्चात्तले विरामकाले विवाहकाले च यात्राशुल्कं वर्धयेत्। तत्काले यात्रां कुर्वतां च वर्धितशुल्के एव यात्रां कुर्यात् च। यदि परिदेवनानि आगच्छन्ति तर्हि पुनर्निर्णयं करिष्यति इति केन्द्रसर्वकारः न्यवेदयत्। इण्डिगो, एर् इण्डिया, स्पैस् जेट् प्रभृतयः विमानयात्रा सङ्घाः युद्धपश्चात्तले वर्धित इन्धनदौर्लभ्यात् यात्रासेवनकर्तृविषये प्रतिसन्धिरूपेण एव वर्तन्ते। इन्दोनेष्या राज्ये वर्तमानस्य प्रब्बनन् इति प्रशस्तदेवालयसमुच्चयस्य पुनरुद्धारणे भारतराष्ट्रस्य अपि भागभाक्त्वं सम्भविष्यति। इन्दोनेष्या राजधान्यां जकार्ता नगरे सम्पत्स्यमानायां चर्चायाम् इयं पद्धतिः द्वे राष्ट्रे सघट्टरूपेण प्रवर्तयितुं निश्चिक्यतुः। 9मे शताब्दे इन्दोनेष्या राष्ट्रे मध्य जावा देशे एव क्षेत्रसमुच्चयः निर्मितमासीत्। सञ्जय राजवंशकाले एव अस्य निर्मितिः। 40-200 देवालयानां समुच्चयः भवति प्रब्बनन् नाम देवालय समुच्चयः। इन्दोनेष्या राष्ट्रस्य बृहत्तम क्षेत्रसमुच्चयः अयं युनेस्को विश्वपैतृककेन्द्रेषु एकः भवति। ब्रह्मविष्णुमहेश्वराणां प्रधानप्रतिष्ठाः एव तत्र सन्ति। समानरीत्या पार्श्ववर्तिनि सेवु प्लावोडान् मन्दिराणि अपि पुनर्निर्मास्यति इति इन्दोनेष्या सर्वकारः प्रस्तावयति स्म। धन्यवादः।